पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता। पश्यैतां पाण्डुपुत्राणां पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं आचार्यमहतीं च मूं व्यूढान् द्रुपदपुत्रेण व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता तव शिष्येण धीमता। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता।